आलाश्यमाहात्म्यं द्विषष्टितमोऽध्यायः मध्यारण्यक वेर अनुग्रहः कुलेशपाण्ड्या कृता स्तुतिः कुलेश्वरः महानी भारण्यान् दरकनकपद्माकरतडी महेन्द्राणि दाष्टद्विपधृतविमानोदवसितं महालीलाभूति प्रकटितविशिष्टात्मविभवं महादेवं वन्दे मधुरसबराक्षी सकचरं महामादङ्गा रुग्धरवशनमद्रीन्द्रदनया महाभाग्यं मध्यान्दककरडीकण्ठीरवरं महाभोगीन्द्रोद्यत् घनमणिकणालङ्कृततनुं महादेवं वन्दे मधुरसबराक्षी सकचरं महादुक्ताम्बोधौ मदनजवशम्पूतमशितं महाकालं कण्ठे शकलभयभङ्काय दततं महाकारुण्याब्धिं मधुमधुनदृक्तोरचरणं महादेवं वन्दे मधुरसबराक्षी सकचरं नमन्नालीघाम्बुजभवशुणा क्षीरमकुटी लसन्माणिक्यांशो स्फुरदरुणबाधां च युगलम् अमन्धानन्दाब्धिं हरिनयनवत्पाजितपदं महादेवं वन्दे मधुरसबराक्षी सकचरं समीरा हारेन्द्राङ्गदमखिललोकैकजनकं समीराहारात्मप्रवनजनकृद्भत्मनिलयं सुमीनाक्षी वक्त्राम्बुजतरुणशूर्यं सुमनसं महादेवं वन्दे मधुरसबराक्षी सकचरं नदा गौकारण्या नलमनिलपुङ्गानदवलयं क्षुधां शौरदाशं शिरसि ददतं जग्तुषुतया वदान्यानामाद्यं वरविबुधवन्द्यं वरगुणं महादेवं वन्दे मधुरसबराक्षी सकचरं तशास्य अहङ्कार त्रिवकुलिसिधाङ्कुष्ठनगरं निशानाद श्रीझिन्निधवदनबिम्बं निरवतिं विशालाक्षं विश्वप्रभवभरणाभायकरणं महादेवं वन्दे मधुरसबराक्षी सकचरम् अनाकारं हारीकृतभुजगराजं पुरगरं शनादं सर्वाण्या सरसिरुगभद्राय ततृषं दिनारम्भादित्यायुतसदनिभानन्दवपुषं महादेवं वन्दे मधुरसबराक्षी सकचरम् उमाभीनोधुङ्गस्तनदडलच कुङ्कुमरचस् समाहाराद्यन्दारुणविपुलधोरन्दरललं रमावाणीन्द्राणीरधिविरचिताराधदनवितिं महादेवं वन्दे मधुरसबराक्षी सकचरं धराभादस्वाहा शकचर जगत्प्राणशशभृत् सुराद्वाहर्नाधाद्वरकरचरीरं शशिधरं सुराहारास्वादादिशयनिजवाचं शुकरं महादेवं वन्दे मधुरसबराक्षी सकचरं धरापीडं धाराधरकलशमाकाशवभुषं तराभृद्धोर्दण्डं तपनशशिवैश्वानरदृशं विराजन्नक्षत्र
शवमुदरीभूतजलधिं महादेवं वन्दे मधुरसबराक्षीसकचरम् सुवर्णाङ्गाम्बोजसनदृकदीधूराङ्घ्रिशिरसं सुवर्णाहारस्रक्सुरविडपिशाकायदभुजम् अपर्णाभाद